श्री गणेशाय नमः। गंगाधर अष्टकम्। क्षीराम्भो निधि मंथनोद्भव विषाद संदय्यमानान् सुरान् ब्रह्मादीनवलोक्य करुणया हालाहलाख्यं विषम् निःसङ्कं निजलीलया कबलयन् लोकान् ररक्षादरात् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। क्षीरं स्वादुनिपीय मातुलगृहे गत्वा स्वकीयं गृहम् क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। मृत्युं वक्षसि ताडयन् निजपदध्यानेकभक्तं मुनिं मार्कण्डेयमपालयत् करुणया लिङ्गाद्विनिर्गत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। व्यूढं द्रोणजयाद्रथादिरतिखैः सैन्यं महत् कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवान् अमोघविषयं दिव्यास्त्रमुद्बोधयन् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। पालं सेवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलम् खिद्यन्तं तव मूर्धनि पुष्पनिचयं दातुं समुद्यतकरं दृष्ट्वा नम्य विरिञ्चिरम्यनगरे पूजां त्वदीयं भजन् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। संत्रस्तेषु पुरासुरभयात् इन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा सुरारीन् क्षणात् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। स्रोतस्मार्थपथे पराङ्मुखीमपि प्रोद्यन् महापातकम् विश्वातीतमपि त्वमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयो निधिरिति प्राप्त प्रसिद्धिः पुरा आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। गाङ्गं वेगमवाप्य मान्यविबुधैः वोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनुतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीम् आपूरयन् पावनीम्
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दह्यमानान् सुरान् ब्रह्मादीनवलोक्य करुणया हालाहलाख्यं विषम् निःसङ्कं निजलीलया कबलयन् लोकान् ररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहम् क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायण स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन् निजपदध्यानेकभक्तं मुनिं मार्कण्डेयमपालयत् करुणया लिङ्गाद्विनिर्गत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायण स भगवान् गङ्गाधरो मे गतिः व्यूढं द्रोणजयाद्रथादिरतिखैः सैन्यं महत् कौरवम् दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवान् अमोघविषयं दिव्यास्त्रमुद्बोधयन् आर्तत्राणपरायण स भगवान् गङ्गाधरो मे गतिः पालं सेवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलम् खिद्यन्तं तव मूर्धनि पुष्पनिचयं दातुं समुद्यतकरम् दृष्ट्वा नम्यविरिञ्चिरम्यनगरे पूजां त्वदीयं भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरभयात् इन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा सुरारीन् क्षणात् आर्तत्राणपरायण स भगवान् गङ्गाधरो मे गतिः स्रोतस्मार्थपथे पराङ्मुखिमपि प्रोद्यन्महापातकम् विश्वातीतमपि त्वमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयो निधिरिति प्राप्तप्रसिद्धिः पुरा आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्य मान्यविबुधैः वोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनुतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीम् आपूरयन्
पावनीम् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दह्यमानान् सुरान् ब्रह्मादीनवलोक्य करुणया हालाहलाख्यं विषम् निःसङ्कं निजलीलया कबलयन् लोकान् ररक्षादरात् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। क्षीरं स्वादुनिपीय मातुलगृहे गत्वा स्वकीयं गृहम् क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। मृत्युं वक्षसि ताडयन् निजपदध्यानेकभक्तं मुनिं मार्कण्डेयमपालयत् करुणया लिङ्गाद्विनिर्गत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। व्यूढं द्रोणजयाद्रथादिरतिखैः सैन्यं महत् कौरवम् दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवान् अमोघविषयं दिव्यास्त्रमुद्बोधयन् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। बालं सैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलम् खिद्यन्तं तव मूर्धनि पुष्पनिचयं दातुं समुद्यतकरम् दृष्ट्वा नम्य विरिञ्चि रम्यनगरे पूजां त्वदीयं भजन् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। सन्त्रस्तेषु पुरासुरभयात् इन्द्रादिवृन्दारके स्वारूढो धरणीरथं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा सुरारीन् क्षणात् आर्तत्राणपरायण स भगवान् गंगाधरो मे गतिः। स्रोतस्मार्थपथे पराङ्मुखिमपि प्रोद्यन्महापातकम् विश्वातीतमपि त्वमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयो निधिरिति प्राप्तप्रसिद्धिः पुरा आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। गाङ्गं वेगमवाप्य मान्यविबुधैः वोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनुतो
रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदीम् आपूरयन् पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः।